नमः समेभ्यः भाषाप्रेमिभ्यः विशेषतः संस्कृतानुरागिभ्यः। भाषास्थितिं देशे अथ शास्त्रीयभाषासु स्थितिं ज्ञातुम् अद्य वयं सम्पर्कसाधिताः स्मः चमुकृष्णशास्त्रीवर्येण सह। असौ तत्र भारतीयभाषासमितेः अध्यक्षत्वं निभालयति। महोदय, वार्तावल्यां स्वागतम् अथ नमस्कारः। मम प्रथमः प्रश्नः यत् अनतिचिरमेव पञ्चभाषाः शास्त्रीयभाषात्वेन ख्यापितं गताः सन्ति। तावत् शास्त्रीयभाषास्वरूपस्य शास्त्रीया परिभाषा का इत्येव तावत् भवान् विज्ञापयतु। कामपि भाषां यदि शास्त्रीयभाषा इति उद्घोषयितुम् इच्छामः तर्हि तस्याः भाषायाः इतिहासः सार्धैकसहस्रवर्षतः 2000 भवेत्। तस्य पुरातनत्वं तावत् सुदीर्घं प्राचीनं स्यात् इति एकः विषयः। द्वितीयः विषयः, तस्यां भाषायां मूलभूतं तद्भाषीयं साहित्यं भवेत्। अन्यभाषाभ्यः साहित्येभ्यः स्वीकृतं न, स्वीयं स्वतन्त्रं साहित्यं भवेत्, मौलिकं साहित्यं भवेत् इति द्वितीयः विषयः। तृतीयः विषयः, सा भाषा तत्र विशिष्टा भवेत्। आधुनिकभाषातः सा भाषा अधिकविशिष्टा भवेत्, किञ्चित् विशिष्टा भवेत्। चतुर्थं, इतिहासः यथा प्राचीनः, तत्कालीनः ग्रन्थाः, लिखितसाहित्यम् अपि भवेत् इति एवं चत्वारः अंशाः तत्र शास्त्रीयभाषात्वेन परिगणनाय मुख्यभूताः भवन्ति। वस्तुतः संस्कृतमपि शास्त्रीयभाषात्वं स्वस्यां समाविशति। अहं ज्ञातुकामः यत् काः अन्याः हि भाषाः याः साधारणजनाः न जानन्ति यत् वस्तुतः इमाः भाषाः अपि शास्त्रीयाः भाषाः इति। इदानीं यासां भाषाणां शास्त्रीयभाषा इति उद्घोषणा अभवत्, ताः तु ज्ञायते एव। पाली, प्राकृत, बङ्ग्ला, असमिया अपि च मराठी इति पञ्चभाषाः। पुनश्च पूर्वं षड्भाषाः एवं प्राचीनभाषाः इति घोषिताः: तमिळ्, मलयाळं, कन्नड, तेलुगु, ओडिया, उत्कलभाषा। एवं एताः पञ्चभाषाः। पुनः संस्कृतं षड्भाषाः। एवं प्राचीनं पूर्वं घोषिताः षड्भाषाः, इदानीं घोषिताः पञ्चभाषाः आहत्य 11 भाषाः अभवन्। इङ्ग्लिश् मध्ये क्लासिकल् लैङ्ग्वेज् इति कथ्यते खलु, एतस्य हिन्दीभाषायां संस्कृतभाषायां शास्त्रीयभाषा इति इदानीम् उच्यते। हिन्दीभाषायां, मराठीभाषायाम् अभिजातभाषा इति कथ्यते क्लासिकल् लैङ्ग्वेज् इत्यस्य। तेलुगुभाषायां पुरातनभाषा इति कथ्यते। कन्नडभाषायां प्राचीनभाषा इति कथ्यते। एवं विविधभारतीयभाषासु एतासां नाम संस्कृतशब्दाः एव। एते सर्वे अपि शब्दाः संस्कृतशब्दाः पर्यायवाचिनः भवन्ति। शास्त्रीयभाषा, अभिजातभाषा, प्राचीनभाषा, पुरातनभाषा इत्यादि रूपेण। महोदय, शास्त्रीया भाषा वस्तुतः लोके तत्र प्रयुक्ताः न भवन्ति। शास्त्रीयाः भाषाः इति तावत् साधारणम् अवगमनं भवति। यथा संस्कृतं यथा उच्यते यत् शास्त्रीया भाषा अपि लौकिकी भाषा अपि, तर्हि द्वयोः मध्ये तत्र कः भेदः? वस्तुतः सर्वाः आधुनिकभाषाः याः सन्ति ताः सर्वाः अपि भाषाः प्राचीनभाषायाः एव परम्परारूपेण अग्रे अनुवर्तमानाः भाषाः सन्ति। तेषामेव समये समये सर्वासु अपि भाषासु किञ्चित् नूतनाः शब्दाः युक्ताः भवन्ति। देशभेदात्, कालभेदात् उच्चारणे अपि भेदाः आयान्ति। विषयभेदात् शब्दावली नूतना प्रविष्टा भवति। एवं विषय आद्यता अपि परिवर्तनं भवति। यथा अद्यत्वे टेक्नालजी इति यत् कथ्यते, ते विषयाः भाषासु अधिकतया प्रयुज्यन्ते। एवं प्रकारेण भाषासु कालान्तरेण गच्छता कालेन कतिचन परिवर्तनानि आयान्ति। तस्य अर्थः एवं न यत् प्राचीनभाषा भिन्ना, आधुनिकभाषा भिन्ना इति, परन्तु तत्र प्राचीनभाषा शास्त्रीयभाषाणां लक्षणे अपि तदपि उक्तमस्ति यत्
भाषा अद्य व्यवहारे नास्ति चेदपि तस्य ग्रन्थराशिः साहित्यराशिः उपलभ्यते चेत् सा अपि शास्त्रीयभाषा इति रूपेण परिगणयितुं शक्यते इति। तर्हि अहं ज्ञातुकामः यत् संस्कृतेन सह तत्र एतासां भाषाणां विशेषसम्बन्धः कीदृशः? सर्वासां भारतीयभाषाणां परस्परं सम्बन्धः अस्ति। तत्र सर्वासु अपि भारतीयभाषासु 50-60% शब्दानां प्रमाणं तु संस्कृतशब्दाः भवन्ति। अक्षरमालासु समानता अस्ति, ध्वनिव्यवस्थायां समानता अस्ति, वाक्यरचनायां समानता अस्ति, व्याकरणे अपि बहवः साम्यानि सन्ति, प्रत्ययाः बहवः समानाः भवन्ति। अतः एताः सर्वाः अपि भारतीयभाषाः एकपरिवारसदस्याः सन्ति। भारतीयभाषाणाम् एवं महान् सम्बन्धः अस्ति ध्वनिदृष्ट्या, वाक्यदृष्ट्या, व्याकरणदृष्ट्या, शब्दानां दृष्ट्या, पुनश्च साहित्यदृष्ट्या अपि। अद्यत्वे आधुनिककाले बहवः विषयाः विश्वतः सर्वतः स्वीकृताः, परन्तु प्राचीनकाले सर्वास्वपि भारतीयभाषासु यत् साहित्यं, विशेषतः शास्त्रीयभाषासु यत् साहित्यं निर्मितं, तस्य साहित्यस्य मूल विषयाणां मूलस्रोतः संस्कृतसाहित्यमेव। अपि च संस्कृतसाहित्येन अपि भाषाणां साहित्यं विषयवस्तु स्वीकृतं। पाली, प्राकृत, तमिळ् इत्यादि भाषाभ्यः विषयवस्तु संस्कृतेन अपि स्वीकृतं। संस्कृतसाहित्यतः विषयवस्तु इतरभाषाभिः अपि स्वीकृतम्। एवं भारते भाषाणां परस्परं सौहार्दम् आसीत्। महोदय, वस्तुतः साधारणीः भाषाः अपि इदानीन्तनाः ये जनाः सन्ति ते तथा न पठन्ति, नाम रुचिपूर्वकं न पठन्ति, केवलं विज्ञानं प्रविधिं नाम एवं विधानेव विषयान् ते पठन्ति। अहं ज्ञातुकामः यत् शास्त्रीयभाषाः पठित्वा ते किं कुर्युः, नाम अध्येतारः किं विधं क्षेत्रं प्रविशेयुः, तर्हि एवं विधस्य प्रश्नस्य किमुत्तरं भवत् तेषाम्? एवं सम्यक् एव उत्तमप्रश्नः पृष्टः। भारतीयतत्त्वानाम् आधारेण भारतस्य विकासः चिन्तनीयः इति। शिक्षानीतौ अपि रूटेड्नेस् इति विषये बहुधा उक्तमस्ति। रूटेड टू अवर कल्चर, रूटेड टू अवर ट्रेडिशन, नॉलेज ट्रेडिशन विशेषतया। तर्हि तदर्थं शास्त्रीयभाषाणां बहु महत्त्वं भवति। केवलं शिक्षाक्षेत्रे न, शास्त्रीयभाषासु विद्यमानज्ञानतः आर्थिकक्षेत्रे, प्रबन्धनक्षेत्रे, विज्ञानक्षेत्रे, राष्ट्रजीवनस्य सर्वेषु क्षेत्रेषु अपि अत्रत्य ज्ञानस्य उपयोगः भवति। सांस्कृतिकक्षेत्रे इत्यादि क्षेत्रेषु अपि सर्वत्र एतासाम् उपयोगः भवति। यः शास्त्रीयभाषाम् अधीतवान् सः एते शोधक्षेत्रे योगदानं कर्तुं शक्नोति, अनुवादक्षेत्रे योगदानं कर्तुं शक्नोति, लेखनक्षेत्रे कार्यं कर्तुं शक्नोति, विज्ञानक्षेत्रे कार्यं कर्तुं शक्नोति। ये सर्वत्र अपि एतेषाम् इदानीम् उदाहरणार्थं लॉ इति विधिक्षेत्रमस्ति। विधिक्षेत्रे एविडेन्स् एकः विषयः। एविडेन्स् विषये प्राचीनभारते किं किं चिन्तनमासीत्? यदि चिन्तनीयं शास्त्रीयभाषाणां ज्ञानम् आवश्यकम्। अतः कोर्ट् अधिवक्तॄणां लॉ क्षेत्र जड्जस् न्यायाधीशाः ये सन्ति तेषां सर्वेषां कृते अपि एतस्य आवश्यकता अस्ति। अतः एतत् शास्त्रीयभाषाः, शास्त्रीयभाषाज्ञानं च केवलं शिक्षाक्षेत्राय सीमितं न भविष्यति, सर्वक्षेत्रेषु सीमितं भवति। टूरिज्म क्षेत्रे अपि एतस्य आवश्यकता भविष्यति। विदेशेभ्यः ये जनाः आगच्छन्ति, भारतं यदि सम्यक् अवगन्तुम् इच्छन्ति तर्हि प्राचीनभारतमपि तैः ज्ञातव्यम् अस्ति। भारतीयता अपि अवगन्तव्या अस्ति, भारतीयसंस्कृतिः अपि अवगन्तव्या अस्ति। तदर्थमपि अतः टूरिज्म क्षेत्रे अपि ये कार्यं कुर्युः तैः अपि एतत् शास्त्रीयज्ञानं प्राप्तव्यमस्ति। तत्र भारतस्य सम्यक् परिचयः कारणीयः चेत् शास्त्रीयभाषासु विद्यमानं ज्ञानं
तैः अपि ज्ञातव्यम्। अतः एतेषां सम्बन्धः इतः परम् अग्रिमविकसितभारते गवर्नमेंट ऑफ इंडिया इत्यस्य यत् 93 डिपार्टमेंट्स् सन्ति, 65 मिनिस्ट्रीस् सन्ति, 65 मन्त्रालयाः सन्ति, तत्र सर्वत्र एतेषां प्रासंगिकता भविष्यति। अतः उद्योगावकाशः अपि भारतीयभाषाणाम् अपि च तत्रापि शास्त्रीयभाषा ज्ञानवताम् उद्योगावसराः अपि रोजगार अवसराः अपि अधिकाः भविष्यन्ति। सत्यं महोदय, अत्र भवता वार्तावल्यै समयः प्रदत्तः, तदर्थमहम् अत्र भवते धन्यवादान् विज्ञाप्य पुनः नौमि। नमस्कारः। गभीरः ज्ञानवर्धकः च संवृत्तः शास्त्र